गंगालहरी श्लोक क्रमांक 43 ते 48. नरान् मूढान् सन्तज जनपदसमासक्तमनसो हसन्तस्सोल्लासं विकचकुसुमाव्रातमिषत पुनानासौरभ्ये सततमलिनो नित्यमलिनान् सखायो नः सन्तु त्रिदशतटिनीतीरतरवः यजन्ते के देवान् कठिनतरसेवा सदपरे वितानव्यासक्ता यमनियमरक्ता कतिपये अहं तु त्वन्नाम स्मरणभृतकामस्त्रिपथगे जगज्जालं जाने जननि तृणजालेन सदृशम् अविश्रान्तं जन्मा वधिसुकृतजन्मार्जनकृतां सतां श्रेयकर्तुं कति न कृतिनः सन्ति विबुधाः निरस्तालम्बाना अकृतसुकृतानां तु भवतिं विनामुष्मिन् लोके न परमपलोके हितकरं पयपीत्वा मातस्तव सपदीयातः सहचरैर्विमूढैः संरन्तु क्वचिदपि न विश्रान्तिमगमम् इदानीमुत्सङ्गे मृदुपवनसञ्चारशिशिरे चिरादुन्निद्रं मां सदयहृदयेशायचिरम् बधानद्रागेव द्रढिमरमणीयं परिकरं किरीटे बालेन्दु नियमयमपुन्नपन्नगगणैः न कुर्यास्त्वं हेला मितरजनसाधारणतया जगन्नाथस्यायं सुरधुनिसमुद्धारसमयः शरच्चन्द्रश्वेतां शशिशकलश्वेतालमुकुटां करैः कुम्भाम्बोजे वरभयनिरासौ च विदतिं सुधाधाराकारा भरणवसनां शुभ्रमकर सितां त्वाये ध्यायन् युदयति न तेषां परिभवम्